श्रीगुरुभ्यो नमः। विवेक त्रिपाठी इति नामधेयोऽहं काशीहिन्दुविश्वविद्यालये ज्योतिषविभागीयशोधच्छात्रः। सम्प्रति अहर्गणम् इत्यस्मिन् विषये ईषत् किञ्चित् उपस्थापयितुमिच्छामि। तत्रादौ किन्नाम अहर्गणम् इति जिज्ञासायां सत्याम् अहनां समूहः एव अहर्गणपदेन वाच्यः। अस्माकं शास्त्रे तावत् नवविधकालमानानि प्रोक्तानि सन्ति। कस्मिन् माने तावत् अयं दिनानां समूहः वर्तते इति जिज्ञासा अपि समुदीरेत। तत्र तावत् लोकव्यवहारे दैनन्दिनव्यवहारे अस्माभिः सौर चान्द्र आर्क्ष पुनः सावनम् एतेषां चतुर्णां मानानां व्यवहारः क्रियते। वर्षायनर्तुयुगपूर्वकमत्र सौरात् मासास्तथा च तिथयस्तु हिनांशुमानात् यत्कृच्छ्रसूतकचिकित्सितवासराद्यं तत्सावनाच्च घटिकादिकम् आर्क्षमानात्। एवं रूपेण दैनन्दिनव्यवहारः एतेषां चतुर्णां मानानां भवति। अत्रापि चतुर्णामपि मानानाम् अमीषां दिनानि अपि भवन्ति, मासाः अपि भवन्ति, पुनः वर्षाण्यपि भवन्ति। अतः किन्तु अस्माकं दिनानां, यतोहि अहर्गणः इत्युक्ते अहनां दिनानां समूहः इति अपेक्षते, तत्र सौर चान्द्र नाक्षत्राणाम् अपेक्षया यत् सावनदिनं वर्तते स च लोके अन्येषां मानानाम् अपेक्षया सामान्यतया अधिकः दृष्टिपथं भवति अथवा दृष्टिगोचरे सम्यक्तया आयाति। यतोहि एकस्याः तिथेः समाप्तिः कदा जायते, पुनः अग्रिमायाः तिथेः आरम्भः कदा इति गणितपद्धत्या एव सामान्यतया अस्माभिः अवगन्तुं शक्यते। अथवा नक्षत्रे एवं सौरेऽपि एतादृशी एव स्थितिः। किन्तु उदयात् उदयं भानोः भूमिसावनवासरः इति वदेन सूर्यस्य उदयात् अग्रिमोदय अवधिः या वर्तते सैव सावनपदेन वाच्या। एवं सूर्यस्य उदयः तु लोके सर्वैरेव सामान्यस्थूलदृष्ट्या अपि अवगन्तुं शक्यते। अतः अत्र सावनपदेन अस्माभिः दिनानां व्यवहारः क्रियते। अतः अहर्गणे तावत् दिनानां यत् समूहः वर्तते स च सावनदिनानां समूहः इति तावत् अवगन्तव्यम्। एवं वस्तुतः अहर्गणानां समूहः कुतः इत्युक्ते सृष्ट्यादितः अथवा कल्पादितः युगादितः शकादितो वा अभीष्टकालात् नाम वर्तमानदिनपर्यन्तं येऽपि यान्यपि दिनानि अतीतानि त एव अत्र अहर्गणपदेन ज्ञेयानि। एवं अस्माकं सिद्धान्तग्रन्थेषु सर्वेष्वपि यतोहि अहर्गणेनैव मध्यमग्रहाः पुनः स्पष्टग्रहादिकाः जायन्ते, सर्वं सामान्यतया अनेनैव ग्रहगणनादिकं सिद्ध्यति। अतः अहर्गणम् अतीव महत्त्वपूर्णं स्थानं स्वयमेव भजते। सूर्यसिद्धान्तोक्तदिशा अत्र अहर्गणसाधनम् उपस्थाप्यते। सूर्यसिद्धान्ते तावत् अत ऊर्ध्वम् अमीयुक्ताः गतकालाब्धसङ्ख्यया मासीकृता युतामाशैः मधुशुक्लादिभिर्गतैः पृथक्स्थास्तेधिमासघ्नाः सौरमासविभाजिताः लब्धादिमासकैर्युक्ताः दिनीकृत्य दिनान्विताः दुष्टाः तिथिक्षयाभ्यस्ताः चान्द्रवासरभाजिताः लब्धोनरात्रिरहिता लङ्कायाम् आर्धरात्रिकः सावनो द्युगणः पुनः सप्तभिः क्षयितः शेषः सूर्याद्यो वासरेश्वरः। एवं रूपेण अन्तिमायां पङ्क्तौ तु सप्तभिः क्षयिते सति नाम विभाजिते सति यत् शेषः प्राप्यते सैव तावत् वारपतिः भवति, दिनपतिः भवति इति। किन्तु ततः प्राग् लङ्कायाम् आर्धरात्रिकः अहर्गणः कथम् आनीयते सः विषयः उपस्थापितः वर्तते। तर्हि अत्र प्रथमा एव पङ्क्तिः वर्तते अत ऊर्ध्वम् अमीयुक्ताः। अत ऊर्ध्वं नाम अनेन श्लोकेन पूर्वम् ऊर्ध्वं खचतुष्कयमाद्र्यग्नि शररन्ध्रनिशाकराः इत्येवं रूपेण एका सङ्ख्या उक्ता वर्तते। सा एव सङ्ख्या सृष्ट्यादितः कृतयुगान्तात् पूर्वं यावन्ति अपि सौरवर्षाणि अतीतानि तस्य मानं वर्तते। यतोहि ग्रन्थकर्ता स्वयमेव नाम सृष्ट्यादितः एतस्य कृतयुगान्तात् पूर्वं
कृतयुगान्तात् पूर्वं यावन्तोपि मानं गतं, यतोहि तेषां ग्रन्थस्य रचनाकाले तावदेव मानं नाम 28तमस्य महायुगस्य कृतयुगः अतीतः आसीत्। अतः तावती गणना तैः श्लोके एव कृत्वा खचतुष्कयमाद्रग्नि शररन्ध्रनिशाकरः इत्येवं रूपेण दत्ता। ततः अग्रे गतकालाद् संख्यया तत्र युक्ता कार्या, अर्थात् कृतयुगान्तात् परं द्वापरयुगः पुनः त्रेतायुगः, इमौ द्वौ युगौ अतीतौ। अतः एतेषां मानानि तत्र योजनीयानि। तदनन्तरं कलियुगस्यापि वर्तमानकाले 26,100 वर्षाणि अतीतानि। अतः तावन्ति वर्षाणि तत्र संख्यायां योजनीयानि। योजिते सति सृष्ट्यादितः गतसौरवर्षपर्यन्तम् अस्माकं पार्श्वे गतसौरवर्षाणि प्राप्यन्ते। एवं एव गतसौरवर्षाणि किमित्युक्ते 12 सङ्गुणनीयानि। किमर्थमित्युक्ते एकस्मिन् सौरवर्षे अथवा एकस्मिन् वर्षे 12 मासाः भवन्ति। अतः सृष्ट्यादितः गतवर्षपर्यन्त ये गतसौरवर्षाणि सन्ति तानि 12 यदि सङ्गुण्यन्ते तर्हि ते तावत् गतमासाः जायन्ते। एवं 12 सङ्गुणिते सति गतवर्षपर्यन्त गतसौरमासाः सञ्जाताः। तेषु गतसौरवर्षेषु किम् इत्युक्ते अभीष्टवर्षस्य यावन्तोपि सौरमासतुल्य चान्द्रमासाः अतीताः ते तत्र योजनीयाः। एवं योजिते सति गतमासपर्यन्त गतसौरमासाः अस्माकं कृते प्राप्यन्ते। एवं अतः गतकालाब्ध संख्या मासीकृताः जाताः मधुशुक्लादिभिः गतैः मासैः अस्माभिः ते योजिताश्च। अतः योजिते सति गतमासपर्यन्त गतसौरमासाः सञ्जाताः। एवं इतः अग्रे द्विष्ठाः अथवा पृथक्स्थाः एकत्र किं करणीयं नाम पृथक्स्थाः नाम द्विषु स्थानेषु स्थाप्याः पृथक्स्थास्ते अधिमासघ्नाः सौरमासविभाजिताः। इदानीम् अस्माकं कृते अपेक्षितं किम् इत्युक्ते तेषां सौरमासानां चान्द्रीकरणम् अपेक्षितं। तर्हि उच्यते किल दर्शाग्रतः संक्रमकालतः प्राक् सदैव तिष्ठेत् अधिमासशेषम्। अतः यतोहि ते सौरमासाः अधिमासेन युक्ताः, यतोहि दर्शाग्रतः परमेव सूर्यसङ्क्रान्तिः भवति। अस्माभिः तत्र मासाः अपि सूर्यसङ्क्रान्ति उपलक्षिताः गृहीताः। अतः ते मासाः यतोहि अधिमासयुक्ताः, अतः आदौ अस्माभिः अधिमासानयनं कार्यम्। अधिमासानयनाय अत्र एकः त्रैराशिकः एव उपस्थापितः वर्तते। कथम् इत्युक्ते युगीयसौरमासाय यदि युगीय अधिमासाः लभ्यन्ते तदा इष्टसौरमासेषु कियत् इति लब्धिः कियत् इति सति तत्र लब्धाधिमासाः अस्माकं कृते प्राप्यन्ते। एवं ते लब्ध अधिमासाः यदि गतमासपर्यन्त गतसङ्क्रान्त्यवधिकाः ये गतसौरमासाः सन्ति तेषु यदि योज्यते तर्हि किम् इत्युक्ते अस्माकं कृते गतमासपर्यन्तावधिकाः गतचान्द्रमासाः प्राप्यन्ते। एवं इदानीं ते चान्द्रमासाः दिनीकृत्य नाम 30 किं करणीयाः सङ्गुणनीयाः। 30 सङ्गुणिते सति यतोहि एकस्मिन् मासे 30 दिवसाः, अतः 30 सङ्गुणिते सति ते गतमासपर्यन्त चान्द्रदिवसाः भवन्ति। एवं तेषु चान्द्रदिवसेषु वर्तमानमासस्य यावत्यः अपि तिथयः अतीताः ताः अपि तत्र योजनीयाः। एवं वर्तमानमासस्य गततिथीन् योजिते सति किं भवति इत्युक्ते अस्माकं पार्श्वे गततिथ्यन्तकालिकाः सृष्ट्यादितः तिथिमानानि नाम गतचान्द्रदिनानि तत्र प्राप्यन्ते। एवं इदानीं गततिथ्यन्तकालिकानि यदि गततिथ्यन्तकालिकः आहर्गणः यदि प्राप्तः वर्तते तर्हि अथवा गततिथ्यन्तकालिकाः चान्द्रदिनाः यदि तत्र प्राप्ताः सन्ति तर्हि इदानीं तेषां सावनीकरणम् अपेक्षते। सावनीकरणार्थम् अस्माभिः किं क्रियते इत्युक्ते तिथ्यन्तसूर्योदययोस्तु मध्ये सदैव तिष्ठत्यवमावशेषम् इति उच्यते। अर्थात् तिथ्यन्तात् पुनः सूर्योदयात् पूर्वं तिथ्यन्तात् परं यः मध्ये अवशिष्टः कालः भवति सैव तावत् अत्र अवमसंज्ञकत्वेन उच्यते। अतः अस्माकं गततिथ्यन्तकालिकाः ये चान्द्रदिवसाः सन्ति सृष्ट्यादितः
ते तावत् अवमशेषेण युक्ताः सन्ति। अतः अत्र त्रैराशिकद्वारा अनुपातेन ते अवमशेषाः ज्ञात्वा तान् गततिथिभिः यदि वयं विशोधयामः तर्हि ते उदयकालिकाः नाम उदयकालिकाः सावनमानेषु तत् मानं प्राप्यते। तर्हि तद् अनुपातः किम् इत्युक्ते यदि युगीयचान्द्रतिथिषु युगीयतिथिक्षयाः लभ्यन्ते तदा इष्टचान्द्र नाम गततिथ्यन्तावधिकाः सृष्ट्यादितः ये गतचान्द्रदिनानि सन्ति तानि एव अत्र यदि संगुण्यन्ते युगीयतिथिक्षयेषु पुनः चान्द्रतिथिषु विभज्यते तदा अस्माकं कृते इष्टतिथिक्षयः प्राप्यते। सैव इष्टतिथिक्षयः सृष्ट्यादितः गततिथ्यन्तावधिकचान्द्रदिनेषु विशोध्यते तदा अस्माकं कृते किम् इत्युक्ते लङ्कायाम् आर्धरात्रिकालिकः अत्र अहर्गणो प्राप्यते। एवम् अयमेव अहर्गणः यदि सप्तभिः क्षयितः नाम यतोहि एतत्तु दिनानां समूहः एवं सप्तभिः भागाहारः एव कुतः क्रियते इत्युक्ते वासराः सप्तैव भवन्ति। अतः सप्तभिः अहर्गणः भाजिते सति यद्लब्धिः प्राप्यते तावन्ति तु एतानि दिनाधिपाः तावताः दिनाधिपाः तु अतीताः। शेषः यः वर्तते सः रव्यादिक्रमेण अत्र अस्माभिः वासराधिपाः ज्ञेयाः। अत्र तावत् मया एकम् उदाहरणमपि चैत्रकृष्णद्वादश्याः पुनः संवत् 2090 आङ्ग्लदिनाङ्क 16/3/2026 इत्यस्य दिनाङ्कस्य कृतं वर्तते। भवन्तः यदि पश्यन्ति तर्हि अत्र आहर्गणसाधनम् इति दत्तं वर्तते। अत्र तावत् एकस्य महायुगस्य मानं पुनः मन्वन्तरस्य मानं षड्मनूनां तु मानानि सम्पीड्य एवं तत्सन्धिभिः सह कालः वैवस्वतमनोः युगानां त्रिघनं यद्जातं तदनन्तरं कृतयुगमपि अतीतं तस्यापि मानमत्र योजितं वर्तते। पुनः सृष्टेः कालं विशोधिते सति अत्र अस्माकं अत ऊर्ध्वम् अमियुक्ताः इत्यत्र या संख्या प्रोक्ता आसीत् सैव संख्या अत्र अस्माभिः आनीता वर्तते। खचतुष्क यम अद्रि खचतुष्क यमाद्रग्नि पुनः शर रन्ध्र निशाकराः एवं रूपेण सा संख्या अत्र प्राप्ता वर्तते। ततः अग्रे गतकालाद्य सृष्ट्यादितः गतसौराब्दाः अत्र अस्माभिः प्राप्ताः सन्ति। ततः अग्रे अत्र अस्माभिः एतद् त्रेतायुगस्य पुनः द्वापरयुगस्य पुनः एतत् कलियुगस्य एवं रूपेण मानं स्वीकृतं वर्तते। एवं मानं स्वीकृत्य अत्र तावत् यदि भवन्तः पश्यन्ति तर्हि अत्र अस्माभिः एतत् गणना अपि तत्र कृता वर्तते। तदनन्तरम् अस्यां संख्यायाम् एतानि वर्षाणि योजिते सति एतावन्तः मासाः प्राप्यन्ते। पुनः तदनन्तरं मासीकृताः अर्थात् गतवर्षपर्यन्तं ये गतसौरवर्षाणि आसन् 12भिः संगुण्य गतवर्षपर्यन्तगतसौरमासाः। तदनन्तरम् अत्र अधिमासघ्नाः पृथक्स्थाः इति यदुक्तमासीत् सैव पृथक्स्थाः अधिमासेन संगुण्य पुनः सौरमासेन विभाजिताः तदेव अस्माभिः अत्र कृतं वर्तते। अधिमासेन संगुण्य पुनः सौरमासविभाजिताः अत्र एतत् तथा सम्यक् न चलति। एवम् अत्र भवन्तः किञ्चित् अत्र दोषः आगच्छति किन्तु अत्र गणना सूत्ररूपेण संस्थाप्य कृता वर्तते। एवं अत्र तावत् गतसङ्क्रान्त्यवधिकगतसौरमासाः प्राप्ताः पुनः त एव अधिमासेन संगुण्य सौरमासेन विभाजिते सति लब्धादिमासाः पुनः अत्र अधिशेषः प्राप्तः पुनः लब्धादिमासकैः युक्ताः तत्र चान्द्रमासाः जायन्ते। एवं चान्द्रमासाः एव दिनीकृत्य नाम 30भिः संगुण्य एतावत् लब्धिः प्राप्ता। एतदनन्तरं सैव लब्धिः गतचान्द्रतिथिषु अत्र चैत्रकृष्ण द्वादशी तिथि वस्तुतः अत्र एकादशी तिथेः स्वीकृतं मानं वर्तते। अतः तत्र तावत् गततिथ्यन्तावधिकाः प्राप्ताः। तदनन्तरम् अत्र तिथिक्षयाः तिथिक्षयेन अभ्यस्ताः चान्द्रवासरेण भाजिते सति लब्धतिथिक्षयाः एवं क्षयशेषः एवं गतदिने नाम अंग्रेजी दिनांक 15 मार्च 2026
अस्मिन् दिनाङ्के तावत् रविवासरः अत्र तावत् अहर्गणे अस्माभिः वासरेश्वर इत्यनेनापि अत्र द्रष्टुं शक्नुवन्ति। अत्र सूत्रमपि प्रायः इदानीं भवन्तः द्रष्टुं शक्नुवन्ति। अतः एवं रूपेण अत्र अहर्गणसाधनम् अस्माभिः कर्तुं शक्यते। धन्यवादाः।